चिदानन्दरूपाय शिवाय ब्रह्मणे नमः। प्रारंभे अस्माकं गुरुवर्यः श्रीशैलजगद्गुरुमहास्वामीनां पादपद्मयोः प्रणम्य अत्र अम्बिकानगरतः आगतवन्तः अम्बिकानगरमहोदयः तेभ्यः अपि नमस्कारं समर्प्य 10 दिनानि भवतां संस्कृतसम्भाषणं कथं करणीयम् इति पाठितवन्तौ। श्री रामकृष्णमहोदयः अनन्तरम् अविनाशमहोदयः प्रकाशमहोदयः गुरुकिरणमहोदयः अनन्तरं दिनद्वयानन्तरम् आगत्य सम्भाषणशिबिरे भागं स्वीकृत्य इतः परम् अत्रैव स्थित्वा भवतां कृते प्रतिदिनं संस्कृतकक्षां स्वीकर्तुं सिद्धाः अस्माकं सिद्धार्थमहोदयः। तेभ्यः अपि नमस्कारं समर्प्य अत्र आगतवन्तः भक्तजनाः विद्यार्थीञ्च सर्वेभ्यः नमस्काराः। इतः परं सर्वे संस्कृते सम्भाषणं करणीयम्, इतः परं सर्वे संस्कृते वक्तव्यं। यदा संस्कृते सम्भाषणं कुर्मः तदा बाह्यः जनाः भक्तजनाः ये आगच्छन्ति ते मम संस्कृतसम्भाषणं दृष्ट्वा श्रुत्वा अस्माकम् उपरि किञ्चित् श्रद्धा स्थापयति, गौरवं ददाति। अतः वयं केवलं संस्कृतं गौरवस्वीकरणार्थं न, गौरवं यदा आगच्छति अस्माकं रक्तकणे कणे संस्कृतम् अस्ति चेदेव गौरवम् आगच्छति। अतः वयं सर्वे श्रद्धया किञ्चित् प्रयासं कृत्वा प्रतिदिनं संस्कृतसम्भाषणं कर्तुं प्रयत्नं कुर्मः। जगद्गुरुमहाभागानाम् आशयः अस्ति यडूरु पाठशालायां सर्वे छात्राः प्रतिदिनं संस्कृते वक्तव्यम्। कर्नाटके ग्रामद्वये इदानीं तत् चलति, एकं मुत्तूरु इति अनन्तरं नन्देश्वरः इति। ग्रामद्वये सर्वदा संस्कृतं वदन्ति इति सर्वे जानन्ति, किन्तु अस्माकं जगद्गुरूणाम् आशयः अस्ति यडूरु पाठशालायामपि सर्वे छात्राः प्रतिदिनं संस्कृतसम्भाषणं कुर्वन्तु इति महोदयस्य आशयः, आशीर्वादः, आदेशः च। अतः वयं सर्वे प्रतिदिनं केवलं गुरुजी ताडयति, गुरुजी तर्जयति इति चिन्तनं कृत्वा सम्भाषणं न। 10 दिनानि सर्वं कार्याणि त्यक्त्वा अत्र आगतवन्तः 4 शिक्षकाः। अतः तस्य कार्य अत्युत्तमतया अत्र 10 दिनानि कृतवन्तः, पाठितवन्तः। तद्वयं प्रतिदिनं किञ्चित् किञ्चित् कन्नडं योजयित्वा प्रयत्नं कुर्मः, अनन्तरं कन्नडं त्यक्त्वा प्रयत्नं कुर्मः। तदा अस्माकं भाषा अपि अभिवृद्धिः भवति, शिरे संस्कृतशब्दाः संस्कृतवाक्यानि अपि स्थिरः भविष्यन्ति। अतः प्रयत्नं कुर्मः। केवलं दूरतः पश्यति चेत् किमपि न लभ्यते, समीपे गत्वा तद् स्वीकर्तुं प्रयत्नं करोति चेदेव लभ्यते। अतः संस्कृतं केवलं 10 दिनानि पठित्वा अनन्तरं पुस्तकानि पेटिकायां स्थापयति चेत् संस्कृतं नागच्छति। किं किं पठितवन्तः वयं, किं किं महोदयाः पाठितवन्तः, तं सर्वं प्रतिदिनं पुस्तकम् उद्घाट्य प्रतिदिनम् एकवारं पठनीयं। तद् किं किम् अस्ति शिरे स्थापयित्वा प्रतिदिनं सम्भाषणं कर्तुं प्रयत्नं करणीयं। यदा तावत् प्रतिदिनम् अभ्यासः प्रयासः भविष्यति, एकदिनं यथा इदानीं भवन्तः सर्वे तद् शब्दं श्रुत्वा तत्र दृष्टवन्तः सर्वे, तथा भविष्यकाले एकदिनम् अस्माकं पाठशालायां सर्वे छात्राः संस्कृते वदन्ति इति सर्वे अत्र पश्यन्ति यडूरु पाठशाला। अतः किं करोति तत् श्रद्धया करणीयम्।
वयं सर्वे अत्र सङ्कल्पं कुर्मः, केवलं पूजासमये पूजार्थं सङ्कल्पं तदन्यत्, किन्तु अस्माकं जीवने एकं सङ्कल्पं कुर्मः, वर्षत्रय अत्र भवन्तः अभ्यासं कुर्वन्ति, अनन्तरं ग्रामं गच्छन्ति, किन्तु वयं जीवनपर्यन्तम् एकम् अनुष्ठानं कुर्मः। अहं यदा पूर्वे जगद्गुरुमहोदय मां प्रेषितवन्तः, कुत्र, काशीनगरं संस्कृतपठनार्थम् अहं तत्र गतवान्। ततः आगत्य वर्षत्रयम् अत्र अहं किञ्चित् प्रयासं कृत्वा सम्भाषणं कर्तुं प्रयत्नं कुर्वन् आसम्। अहम् एकं व्रतं स्वीकृतवान्। किं व्रतं? सप्ताहे एकदिनं, रविवार सोमवारं कदापि एकदिनम् अहं केवलं संस्कृतं वदामि। जनाः भवतः गृहे माता पिता भगिनी ते उपवासं करोति। यदा सप्ताहे एकदिनं वा दिनद्वयं वा कुर्वन्ति, तथा अस्माकम् उपवासः किं? कन्नडम् उपवासं कृत्वा केवलं संस्कृतं वक्तव्यम् इति एकं व्रतं स्वीकरोति चेत् तद् संस्कृतभाषा अभिवृद्धिः भवति। अतः वयं सर्वे इतः प्रारभ्य केवलं संस्कृतं सम्भाषणम्। इदानीम् इतः परं कः कन्नडे सम्भाषणं कुर्वन्ति, एतत् रूल्स् स्ट्रिक्ट् भविष्यति। इतः परं कः संस्कृतं त्यक्त्वा कन्नडे सम्भाषणं करोति तस्य कृते दण्डः भविष्यति, अनन्तरं दण्डः अपि भविष्यति। दण्डे अर्थद्वयं, किं? धनस्य दण्डमेकं, काष्ठस्य दण्डमेकं, दण्डद्वयं भविष्यति। अतः जाग्रतया संस्कृतं व्यवहरन्तु। तदापि कोऽपि संस्कृतं त्यक्त्वा कन्नडे वदन्ति चेत् तम् अन्वेषणं कृत्वा एकं गणं कृत्वा तं प्रेषयामि। कुत्र? गृहं न, कुत्र यत्र कुत्रापि महोदयः सम्भाषणशिबिरे भवति किल, कुत्र सम्भाषणं शिबिरं चलति, तत्र कः संस्कृतं न वदन्ति तान् आहूय अहं तत्र सम्भाषणशिबिरार्थं प्रेषयामि। अत्र भविष्यति चेत् भवतां कृते अत्र स्थित्वा पठितुम् इच्छा अस्ति चेत् कर्तव्यं किमस्ति? केवलं संस्कृतं वक्तव्यम्। अतः प्रयत्नं कुर्वन्तु। भवतः मातापिता अपि बहु आनन्दम् अनुभवन्ति। इदानीं ह्यस्तनवारद्वये रविवारद्वयम् अभवत्। इदानीम् अस्माकं शिबिरप्रारम्भं भूत्वा भानुवासरे भवतां पिता माता दूरवाणीं कुर्वन्ति, तदा फ़ोन् स्विच् आफ़् अस्ति। ते मया दूरवाणीं कृत्वा, गुरुजी मम छात्राः कुत्र सन्ति, ते किं कुर्वन्ति, किञ्चित् फ़ोन् दूरवाणीं ददातु इति उक्तवन्तः। अहं किम् उक्तवान्? इदानीं संस्कृतसम्भाषणं चलति, वारद्वयं सम्भाषणं न भविष्यति। ते संस्कृतसम्भाषणशिबिरे मग्नाः, अतः दूरवाणीं न कुर्वन्तु, मिलितुम् अत्र न आगच्छन्तु इति दूरवाण्याम् अहम् उक्तवान्। तथा तेपि कृतवन्तः। इदानीं भवन्तः यदा भवतां मातापितरौ सह सम्भाषणं कुर्वन्ति, तदा भवन्तः एकं कार्यं कुर्वन्तु। यदा दूरवाणी आगच्छति तदा माता कुशलं वा पिता कुशलं वा इति संस्कृते एकवारं वदन्ति चेत् ते बहु आनन्दम् अनुभवन्ति। अतः किं करणीयं? श्रद्धया संस्कृतं वक्तव्यं। यदा कदापि सेवाकार्यं कुर्वन्ति तथा 1 2 3 इति कण्ठस्थीकुर्वन्तु। यदा कदापि तत्र आगत्य सम्भाषणं कुर्वन्ति मध्याह्ने भोजनानन्तरम् अथवा वस्त्रप्रक्षालनसमये, तदा भवन्तः चेष्टां कुर्वन्ति किल, तदापि संस्कृते एव चेष्टां कुर्वन्तु। यदा स्वप्नाः भविष्यन्ति कनसु, यदा रात्रौ स्वप्नाः आगच्छन्ति, स्वप्नाः अपि संस्कृते एव आगन्तव्यं।
तावत् भवन्तः प्रयासं कुर्वन्तु, तावत् प्रयत्नं कुर्वन्तु। यत्ने कृते यदि न सिद्ध्यन्ति इति एकं वाक्यमस्ति। यत्ने कृते यदि न सिद्ध्यन्ति, यत्नं करोति चेत्, प्रयत्नं करोति चेत् सर्वं लभ्यते एव। अतः मुख्यं विषयम् इत्युक्ते जगद्गुरुमहाभागानाम् आशीर्वादमस्ति मम उपरि, सर्वेषाम् उपरि जगद्गुरुमहोदयानाम् आशीर्वादमस्ति। अतः तद् शीघ्रमेव सिद्ध्यति। अतः सर्वे संस्कृते वदन्तु, सर्वे संस्कृतं सम्भाषणं कुर्वन्तु। इतः परं केवलं दण्डद्वयं भविष्यति इति उक्तवान्। अतः प्रतिदिनं प्रयासेन संस्कृतं वदन्तु। अनन्तरं 10 दिनानि अत्र आगत्य पाठितवन्तौ। मम रामकृष्णमहोदयः, सिद्धार्थमहोदयः, अनन्तरम् अविनाशमहोदयः, गुरुकिरणमहोदयः, प्रकाशः, एते बहु श्रद्धया पाठितवन्तः, बहु श्रद्धया पाठितवन्तः। अत्र भोजनं तथा अस्ति, अत्र व्यवस्था तथा अस्ति, किमपि न उक्तवन्तः। केवलम् अत्र सेवाकार्यार्थं, ते जगद्गुरूणां सेवार्थं, संस्कृतसेवार्थमेव आगतवन्तः अत्र। अतः ते प्रयासं कृत्वा, कार्याणि त्यक्त्वा 10 दिनानि अत्र आगत्य संस्कृतं पाठितवन्तः। तेभ्यः गौरवं कथं ददन्ति भवन्तः? केवलं धनरूपेण न, वस्त्ररूपेण न, गौरवरूपेण मात्रं न। गौरवं कथं ददन्ति इत्युक्ते, भवन्तः यदा संस्कृते सम्भाषणं कुर्वन्ति, ते तस्य गौरवम् इति चिन्तयन्तु। अतः अत्र आगत्य 10 दिनानि संस्कृतं पाठितवन्तः। रामकृष्णमहोदयः, भवन्तः पुनः पुनः अत्र आगच्छन्तु। केवलं शिबिरसमये न, यदा कदापि भवन्तः अत्र गमनमार्गे अस्ति, यदा अथनि इत्यादिकं बिजापुर गच्छन्ति, तदा मार्गे अत्र आगत्य एकदिनम् अथवा दिनद्वयं स्थित्वा, समयमस्ति चेत् पाठयित्वा, अत्र सर्वे छात्राः संस्कृते वदन्ति वा न वा इति दृष्ट्वा, किमपि आवश्यकता अस्ति चेत् मार्गदर्शनं कृत्वा गच्छन्तु इति अहं प्रार्थयामि। अनन्तरम् अविनाशमहोदयाय अहम् एकवारम् अद्य मध्याह्ने उक्तवान्। सः संस्कृतं जानाति, अनन्तरं मराठी, संस्कृत, हिन्दी, इङ्ग्लिश् सर्वं जानाति। अतः अस्माकं पाठशालायाम् इङ्ग्लिश् शिक्षकः आवश्यकः इति, अनन्तरं संस्कृतशिक्षकः आवश्यकः इति पूर्वे वयं प्रचारं कृतवन्तः। जगद्गुरुमहोदय महाभागानाम् आशयः अस्ति, संस्कृतछात्राः केवलं संस्कृते न, इङ्ग्लिश् भाषायामपि सम्भाषणं कर्तुं प्रयत्नं कुर्वन्ति। अतः इङ्ग्लिश् शिक्षकः अत्र आवश्यकः इति चिन्तयित्वा इङ्ग्लिश् शिक्षकमपि अत्र अपैण्ट्मेण्ट् कर्तुं चिन्तनं कृतवन्तः। अतः महोदयाय किञ्चित् विनन्तिं कृतवन्तः। ते केवलं भारतेन देशचतुष्टये तत्र गत्वा तत्र कार्यं कृत्वा इङ्ग्लिश् भाषां सम्यक् जानाति सः। अतः आगामि मासे भवन्तः अत्र समयं यदा मिलति तदा आगच्छन्तु, संस्कृतम्, इङ्ग्लिश् इत्यादिकं भवन्तु, अत्र छात्राणां कृते उपदेशं कुर्वन्तु। ते केवलं शिक्षकाः, ते एकः सैण्टिस्ट् अस्ति। विदेशे सैण्टिस्ट् कार्यं कृत्वा अत्र आगतवन्तः। किन्तु अहं एतावत् चिन्तितवान्, सैण्टिस्ट् अस्ति चेत् कथं भवति इति चिन्तितवान्। तस्य विनयगुण, तस्य सेवामनोभावः बहु अद्भुतमस्ति। अतः महोदयेन सह इति उक्तवान् अहं मध्याह्ने, महोदय किमपि करोतु, अत्र आगत्य इङ्ग्लिश् पाठयतु कृपया इति अहम् उक्तवान्। तदा मासद्वयानन्तरम् आगच्छामि इति उक्तवन्तः। आगच्छन्तु, यदा कदापि समयमस्ति चेत् आगत्य अत्र अस्माकम् आतिथ्यं स्वीकुर्वन्तु इति भवतां कृते अपि अहम् उक्त्वा, नन्देश्वरग्रामतः शिक्षकौ 2 आगतवन्तौ। ते गुरुकिरणमहोदयः, प्रकाशमहोदयः। ते बहु श्रद्धया पाठितवन्तः। तस्य संस्कारः अस्ति तावत्, यदा कदापि गुरूणां पुरतः न उपविशन्ति ते, तस्य गुरवः आदेशं कृत्वा प्रेषितवन्तः, तत्र सम्यक् पाठयन्तु,
तत्र नन्देश्वरग्रामतः भवन्तः गच्छन्ति, अतः तत्र सम्यक् पाठयित्वा संस्कृतप्रचारं कुर्वन्तु इति तस्य गुरूणाम् आदेशः अस्ति। अतः ते आगत्य अत्र किमपि अपेक्षां विना ते कार्यं कुर्वन्ति अत्र। अतः जगद्गुरुमहोदयेन आशीर्वादमपि प्राप्य भविष्यति इदानीम्। अनन्तरं मम नूतनसंस्कृतशिक्षकः सिद्धार्थमहोदयः कुतः आगतवन्तः? मध्यप्रदेशतः कोल्कत्तानगरतः आगतवन्तः। स्वामी विवेकानन्दस्य ग्रामः, तस्य प्रदेशः अस्ति कोल्कत्ता, ततः आगतवन्तः। तेपि बहु संस्कृतं बहु जानाति। संस्कृते व्याकरणं पाठयति, अद्भुतरीत्या व्याकरणं पाठयति, स्वयं गीतां रचयति, स्वयं कथां लिखति। बहुविधगुणाः बहुविधविद्याः अपि महोदये समीपे अस्ति। अतः महोदयस्य मुखतः वयं संस्कृतं पठामः, महोदयस्य मुखतः वयं व्याकरणं शृणुमः। यदा प्रतिदिनं संस्कृतं केवलं वर्षे 10 दिनानि वयं संस्कृतं सम्भाषणं शिबिरं कृत्वा त्यजामि स्म पूर्वे, किन्तु इतः आरभ्य तथा न। यदा संस्कृतं शिबिरं सम्पूर्णम् अभवत्, अद्य श्वःतः एव भवतः संस्कृतकक्षां भविष्यति। संस्कृतविश्वविद्यालयतः एकः पाठ्यक्रमः अस्ति, प्रभा विभा शुभा इति पुस्तकत्रयमस्ति। तद् महोदयः सिद्धार्थमहोदयः श्वःतः आरभ्य भवतां कृते पाठयति। तदपि सम्यक् पाठयन्तु। विश्वविद्यालयतः परीक्षा भवति, प्रथमा काव्य साहित्य इति 3 परीक्षा भवति। अतः भवन्तः तावत् परीक्षा लेखितुं सिद्धाः कथं भवति इत्युक्ते महोदयस्य पाठं श्रुत्वा अध्ययनं कृत्वा तद् परीक्षार्थं सिद्धाः भवन्तु।